नमः सर्वेभ्यः। अद्य दशगणीवर्गे एकादशः पाठः। लोट्लकारे प्रत्ययाः कथं भवन्ति इति अद्य जानीमः। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। आदौ नूतनपाठं दृष्ट्वा अनन्तरं गृहकार्यं पश्यामः। अस्माभिः अधुना द्वयोः सार्वधातुकलकारयोः प्रक्रिया अधीता। एकः टित् लकारः लट् लकारः, अपरः ङित् लकारः लङ् लकारः। सो लट् लकारे कानिचन सूत्राणि यानि दृष्टानि तानि सर्वेषु टित्सु लकारेषु प्रवर्तन्ते। एवं लङ् लकारे अधीतानि कानिचन सूत्राणि सर्वेषु ङित्सु लकारेषु अनुवर्तन्ते। तत्तत् लकार सम्बद्धः विशेषः अपि भवति। यथा व्याकरणे सर्वत्र एवं सामान्यकार्यं विशेषकार्यं। सामान्यतः लकारस्य कार्यं भवति, टित् लकारस्य कार्यं भवति, तत्तल्लकारस्य विशिष्टं कार्यं भवति। सर्वं ज्ञात्वा एव पूर्णतः प्रत्ययाः ज्ञातुं शक्याः। तत्र इमे लट्लकार प्रत्ययाः। ति तः अन्ति अथवा अति झोन्तः इत्यनेन अन्तादेशः। अभ्यस्त सम्यकम् अङ्गम् अस्ति चेत् अदभ्यस्तात् इत्यनेन अदादेशः। सीठः थ मीवः मः न कश्चित् विशेषः ऋत्वं विसर्गः इत्यादिकं विहाय। आत्मनेपदेषु तु ते आते अन्ते से आथे द्वे ए वहे महे इति अदन्तेषु अङ्गेषु प्रत्ययाः। ते क्षम्यतां, ते इते अन्ते से इथे द्वे ए वहे महे इति अदन्ताङ्गेभ्यः प्रत्ययाः। ते आते अते से आथे द्वे ए वहे महे इति अनदन्तेभ्यः अङ्गेभ्यः प्रत्ययाः। तत्र कानि कानि सूत्राणि दृष्टानि इति एकवारं पश्यामः। झोन्तः प्रत्ययावयवस्य झस्य अन्तादेशः भवति। अत् अभ्यस्तात् अङ्गम् अभ्यस्तसंज्ञकम् अस्ति चेत् प्रत्ययावयवस्य झस्य अदादेशः भवति। आत्मनेपदेषु अनतः आत्मनेपदेषु अनदन्तादङ्गात् परस्य प्रत्ययावयवस्य झस्य अदादेशः भवति। टित आत्मनेपदानां टेरे। टित्सु लकारेषु आत्मनेपदप्रत्ययानां टेः एकारादेशः भवति। सर्वत्र ते इते अन्ते सर्वत्र अन्ते श्रूयमाणः एकारः अनेन सूत्रेण निष्पन्नः। थासः से आदेशः। आतोङितः अदन्तादङ्गात् परस्य आकारस्य आते आथे इत्यत्र यः आकारः तस्य इय् आदेशः भवति। यकारस्य लोपो व्योर्वलि इत्यनेन लोपे इते इथे इति रूपम्। अग्रे लङ् लकारः अस्माभिः दृष्टः। तत्र त ताम् अन् स तं त अं व म इति प्रत्ययाः। अभ्यस्तम् अङ्गम् अस्ति चेत् उहु इति भवति झेर्जुस् इत्यनेन। आत्मनेपदेषु त इतामन्त थाः इथां ध्वम् इवहि महि इति अदन्ताङ्गेभ्यः प्रत्ययाः। त आतामत थाः आथां ध्वम् इवहि महि इति अनदन्तेभ्यः अङ्गेभ्यः। लङ् लकारे बहु मुख्यानि सूत्राणि त्रीणि। नित्यं ङितः इतश्च तस्थस्थमिपां तान्तन्तामः। ङित्सु लकारेषु सर्वत्र प्रवर्तन्ते। नित्यं ङितः इत्यनेन वस्मस्तोः सकारस्य लोपः। इतश्च अन्ते विद्यमानस्य इकारस्य लोपः। तस् थस् थ मिप् एतेषां चतुर्णां प्रत्ययानां तां तं त अम् इत्येते आदेशाः भवन्ति। सिजभ्यस्त विधिभ्यश्च अभ्यस्तम् अङ्गम् अस्ति चेत् झेः जुस् आदेशः भवति।
अन्यानि सामान्यसूत्राणि पूर्वमेव ज्ञातानि। झोन्तः आत्मनेपदेष्वनतः आतोङितः लोपोऽव्योर्वलि इति। अधुना तृतीयः लोट् लकारः अस्माभिः आरभ्यते। तत्र लकारविधानं लट् लकारे वर्तमाने लट् इत्यनेन लट् लकारः विहितः। अनद्यतने लङ् इत्यनेन अनद्यतनभूतकालार्थे लङ् लकारः विहितः। लोट् लकारस्तु कालवाचकः न। तत्र सूत्रद्वयेन लोट् लकारः विधीयते। लोट् च आशिषि लिङ् लोटौ इति। लोट् च इति सूत्रात् पूर्वतनं सूत्रमस्ति विधिनिमन्त्रणामन्त्रणाधीष्ट सम्प्रश्न प्रार्थनेषु लिङ् इति। विधि निमन्त्रण आमन्त्रण अधीष्ट सम्प्रश्न प्रार्थना एतेषु षट्सु अर्थेषु तेन सूत्रेण लिङ् लकारः विधीयते। तेष्वेव अर्थेषु अत्र लोट् लकारः विधीयते विध्यादिषु अर्थेषु। पुनः अग्रिमलकारे यदा विधिलिङ् लकारं गच्छामः तत्र विध्यादीनां अर्थं जानीमः। वस्तुतः तत्र पीठिका भागे एव दृष्टः सः अंशः। विध्यादिषु अंशेषु अर्थेषु लोट् लकारः भवति। अपि च आशिषि लिङ् लोटौ आशीरर्थे आशीः अप्राप्त कामना आशीः सामान्यतः आशिष् शब्दस्य आशीर्वादः इत्यर्थः ब्लेसिंग इत्यर्थः अस्ति, किन्तु वस्तुतः इच्छा इत्येव अर्थः। यन्नास्ति तद् भवतु इत्येव इच्छा। नो चेत् तत्र उत्तमपुरुषादिकं प्रयोक्तुमेव न शक्यते। मया एव मम आशीः प्रयोक्तुं न शक्यते। इच्छा एव तत्र तेजस्वी भूयासं वर्चस्वी भूयासं इत्यादिषु इच्छा एव भवति। एवं तस्मिन् अर्थे अपि लिङ् लोट् तत्र लिङ् लकारे भेदः अस्ति। विधिनिमन्त्रणामन्त्रणा इत्यादिना सूत्रेण विहितः विधिलिङ् लकारः, आशीरर्थे विहितः तु आशीर्लिङ् लकारः इति भेदः अस्ति। भेदस्य कारणमस्ति आशीरर्थे विहितस्य लिङ् लकारस्य लिङ्गाशिषि इति सूत्रेण आर्धधातुकत्वं विधीयते। अतः आशीर्लिङ् लकारः आर्धधातुकः, विधिलिङ् लकारः सार्वधातुकः। तत्र महान् भेदः भवति रूपेषु इत्यतः लकारद्वयं, किन्तु लोट् लकारेण उभयोः लकारयोः अर्थः बोध्यते। लोडर्थाः विधिलिङ् लकारस्य ये अर्थाः एवमेव आशीर्लिङ्गः ये अर्थाः ते सर्वेपि अर्थाः लोट् लकारेण बोध्यन्ते, सामान्यार्थाः। एतत् स्मर्तव्यं, लकारविधाने अन्यान्यपि बहु विशिष्टानि सूत्राणि सन्ति। सामान्यसूत्राणि एव अस्माभिः अधुना अधीयन्ते। एवं च विध्यादिषु अर्थेषु आशीरर्थे च लोट् लकारः भवति। तत्र लोट् लकार प्रत्ययानां विषये पश्यामः चेत् वस्तुतः बहूनि सूत्राणि सन्ति। सो लोटो लङ्वत् इत्यतः लोटः इत्यारभ्यते। एरुः सेर्ह्यपिच्च वाच्छन्दसि मेर्निः आमेतः सवाभ्यां वामौ आडुत्तमस्य पिच्च एत ऐ इत्येवं नवभिः सूत्रैः लोट् लकारस्य प्रत्ययानां परिवर्तनं क्रियते। तत्र वाच्छन्दसि इति छन्दोनिष्ठं सूत्रं वेदेषु एव प्रवर्तते इत्यतः अधुना अस्माभिः नाधीयते। अन्येषाम् अष्टानां सूत्राणाम् अर्थः ज्ञातव्यः। प्रसङ्गशः वदामि, तत्र व्याकरणस्य अध्ययने अष्टाध्याय्याः कण्ठस्थीकरणेन महान् लाभः भवति। ऐडियल् क्रमः यत्र भवति तत्र अष्टाध्यायी कण्ठस्था भवेत् इति अस्ति। तत् न क्रियते चेदपि यद्यत् प्रकरणं वयं पठामः तत्तत् प्रकरणसम्बद्धः भागः कण्ठस्थीक्रियते चेत् तत्र महान् लाभः भवति। तत्तु यावत् कुर्मः तावत् न ज्ञायते, किन्तु एतानि सूत्राणि यदि कण्ठस्थानि तर्हि न कदापि लोट् लकारे सन्देहः भवति। अतः मम
विधिः वा निमन्त्रणं वा आमन्त्रणं वा तत्र लाधिकारे यानि सूत्राणि सन्ति तत्र तिङन्तप्रक्रियायां वस्तुतः बहूनां सूत्राणाम् अपेक्षा भवति लकारविधानं विकरणविधानम् अङ्गकार्याणि तु बहूनि सन्ति अतः पूर्णं यद्यपि न शक्यते तत्र यः लघुभागः सो 3 4 77 इत्यारभ्य तत्र लस्य इत्यधिकारः आरभ्यते सो लस्य तिप्तस्झि इतः आरभ्य लाधिकारः इत्युच्यते सो फ्रॉम 3 4 77 till the end of the pada सो छन्दस्युभयथा इति अन्ते सार्वधातुकसंज्ञा अर्धधातुकसंज्ञा अस्ति एवं इट इज हार्डली 40 सूत्रस् तावदेव अस्ति किन्तु तेषां कण्ठस्थीकरणं क्रियते चेत् प्रत्ययपरिवर्तनविषये बहु लाभाय भवति so it hardly takes 2 minutes actually I got the proof today because tatra asmakam shared drive yadasti तत्र मया वस्तुतः इदानीमेव स्थापितमस्ति तत्र लाधिकारः तत्र चाण्टिङ्ग् रिपिटिशन् इति फैल् द्वयमस्ति तत्र चाण्टिङ्ग् इत्युक्ते केवलं पारायणं भवति रिपिटिशन् इत्युक्ते गुरुः एकवारं पाठयति शिष्यः एकवारम् अनुवदति उभयमपि मया स्थापितं केवलस्य लाधिकारस्य कृपया प्रतिदिनं शृण्वन्तु तस्य कण्ठस्थीकरणे प्रयत्नं कुर्वन्तु so it is just 2 or 3 minutes even the longest is just 3 minutes किन्तु प्रतिदिनं क्रियते चेत् निश्चयेन महते लाभाय भवति अस्तु इदानीम् एतेषां सूत्राणाम् अर्थं ज्ञातुं प्रयत्नं कुर्मः तत्र प्रथमं सूत्रम् अस्ति लोटः लङ्वत् बहु मुख्यं सूत्रं लोटः लङ्वत् लोट् लकारस्य लङ् लकारवत् कार्याणि भवन्ति इति सूत्रार्थः लङ् लकारस्य विशिष्य यानि कार्याणि विहितानि तानि कार्याणि लोट् लकारस्य अपि भवन्ति कानि तानि कार्याणि इति चेत् तत्र नित्यं ङितः इतश्च तस्थस्थमिपां तान्तन्तामः इति सूत्रत्रयं यद्दृष्टं तत् अत्रापि भवति अयं लकारः ङित् लकारः न तथापि लोटो लङ्वत् इति अतिदिष्टत्वात् अतिदेशः लङ्लकारस्य कार्याणि लोट् लकारे अपि अतिदिश्यन्ते तेन कारणेन एतेषां कार्याणां प्रसक्तिः भवति एतत् स्मर्तव्यम् अडागमः न अडागमः लकारस्य विहितं कार्यं न तत्र बहुधा बहूनां प्रश्नः भवति अस्तु तर्हि लङ्लकारे यथा तथा लोट् लकारे अडागमः वा इति चेत् न किमर्थं सः लकारस्य कार्यं न अडागमः धातोः विहितः लकारे परे लुङ् लङ् लृङ्क्षु लकारेषु परेषु धातोः अडागमः विहितः एकं क्षणम् एक्स्क्यूज़ मी जस्ट अ मोमेंट एवं त्रीणि सूत्राणि तत्र प्रसक्तानि नित्यं ङितः इतश्च तस्थस्थमिपां तां तं तामः इति तेषु नित्यं ङितः इति लोट् लकारे अपि भवति तस्थस्थमिपां तां तं तामः इति भवति इतश्च इति सूत्रं न भवति किमर्थम् इति चेत् अग्रिमसूत्रेण तस्य अपवादत्वेन इतश्च इत्यनेन इकारस्य लोपः विहितः अग्रिमसूत्रे अपवादभूतं एरुः इकारस्य उकारादेशः विधीयते अतः इतश्च इति न प्रवर्तते लोटो लङ्वत् इत्युक्त्वा अस्माभिः नित्यं ङितः तस्थस्थमिपां तां तं तामः अतः व म भवानि भवाव भवाम तत्र वस्मसोः सकारस्य लोपः भवति तां तं त अम् सो भवतां भवतु भवतात् भवतां तत्र ताम् आदेशः भव भवतं तम् आदेशः भवत त आदेशः आदेशत्रयं भवति पुनः मिपः अमादेशः न भवति अग्रे विशिष्टं सूत्रमस्ति मेर्निः इति अतः लोटो लङ्वत् इति अतिदेशः अतिदेशबलेन नित्यं ङितः इति वस्मसोः सकारलोपः
तस्थस्थ एतेषां त्रयाणां प्रत्ययानां तां तं त एते आदेशाः लोट्लकारे अपि भवन्ति। अग्रिमं सूत्रमस्ति एरुः। एः उः इति छेदः। एः इति इ इत्यस्य षष्ठी विभक्तिः। हरि शब्दस्य यथा हरेः एवं इ इत्यस्य एः। इकारस्य किं भवति? उः। इकारस्य उकारादेशः भवति। लोट्लकारस्य इकारस्य स्थाने उकारः भवति। इदम् इतश्च इति सूत्रस्य अपवादभूतं लोटः विशिष्य विहितत्वात्. So itashcha has a chance for applying in lang, ling and other lakaras. Asya sutrasya tu anyatra kutrapi prasaktihi nasti. Ataha अपवादभूतं सूत्रम् इकारस्य स्थाने उकारः भवति. So ति इत्यस्ति चेत् तु, अन्ति इत्यस्ति चेत् अन्तु. So एरुः लोट्लकार प्रत्ययस्य इकारस्य स्थाने उकारादेशः भवति. लोटो लङ्वत् एरुः सेर्ह्यपिच सेः हि अपित् च सेः हि थासस्से इत्यनेन थासः स्थाने से आदेशः क्षम्यतां थासस्से न एजप्तु सि. सो अत्रापि सि इत्यस्य षष्ठी विभक्तौ सेः इति भवति. परस्मैपदे तिप् सिप्. सो सेः सि प्रत्ययस्य स्थाने हि इति आदेशः भवति. सो द सि is replaced by hi. अपि च किमुच्यते? सेः हि अपित् च. सः हि आदेशः अपित् भवति इति अनेन सूत्रेण उच्यते. कः अर्थः? सि इत्यस्य स्थाने हि आदेशः साक्षात् आदेशः. तत्र अनेकाल्त्वात् सर्वादेशः भवति. अपि च हि आदेशे कृते एरुः इति न प्रवर्तते. The he of the ikara of he is not replaced by eruhu. यतोहि यदि उकारादेशः कर्तव्यः तर्हि केवलं सकारस्य हकारः वक्तुं शक्यः आसीत् अथवा साक्षात् हु इति आदेशः दातुं शक्यः आसीत्. विशिष्य हि इति इकार उच्चारण सामर्थ्यात् तत् कृत्वा तदनन्तरम् एरुः इति न कर्तव्यं. हि इत्येव भवति. हि आदेशः अपित् भवति. किं प्रयोजनं? सार्वधातुकम् अपित्. सिप् प्रत्ययः वस्तुतः पित् प्रत्ययः. किं तस्य आदेशः अपि पित् एव भवति. किन्तु अत्र विशिष्य अपित् इति उक्तत्वात् निद्वद्भावः भवति. निद्वद्भावे सति किङिति च इति गुणनिषेधः. सो हि प्रत्यये परे गुणः न भवति. उदाहरणं बिभेषि. भी धातुः अस्ति. बिभी सि प्रत्ययः. सि प्रत्ययः पित् अतः गुणः भवति बिभेषि. किन्तु यदा हि आदेशः भवति तत्र बिभीः इत्येव रूपं भवति. गुणः न भवति. तदेव अपित्वस्य प्रयोजनं. सेः हि अपिच्च. सो लोटो लङ्वत् एरुः सेर्हि अपिच्च. तत्र यः हि आदेशः विहितः सामान्यतः सर्वत्र भवति. तत्र सेर्ह्यपिच्च इत्यत्र कीदृशम् अङ्गम् इति न निर्दिष्टम्. सर्वेभ्यः अङ्गेभ्यः परस्य सेः सि प्रत्ययस्य हि आदेशः भवति. तदनन्तरम् अङ्गम् आश्रित्य हेः परिवर्तनं भवति. हेः पुनः आदेशाः विहिताः सन्ति. तत्तु अङ्गाधिकारे विधीयते. सो अङ्गम् आश्रित्य भवति इत्यतः अङ्गाधिकारे सूत्राणि सन्ति. हु झल्भ्यः हेः धिः इति सूत्रम्. हु धातुः
जुहोत्यादिगणस्य प्रथमः हु धातुः झलन्तः धातुः यत्र धातोः अन्ते झल् वर्णः झल् प्रतिवर्गं प्रथम द्वितीय तृतीय चतुर्थ वर्णाः श ष सः एते झल् वर्णाः सो हु धातुः अथवा झलन्तः धातुः अस्ति चेत् हि इत्यस्य स्थाने धि आदेशः भवति सो जुहु हि आदौ सिप् अस्ति सिपः स्थाने सेर्ह्यपिच्च इति हि आदेशः हेः स्थाने इदानीं धि इति आदेशः हुजल्भ्यो हेर्धिः अतः जुहु हि इति स्थिते जुहुधि इति भवति एवमेव भिन्द् हि अत्र दकारः भवेत् सो भिन्द् इति अंगं भवति तत्र दकारः झल् वर्णः झलन्तात् धातोः परस्य हेः धकारादेशे भिन्धि इति रूपं भवति हु झल्भ्यो हेर्धिः हु धातोः झलन्ताच्च परस्य हेः धि आदेशः भवति इति प्रथमम् अतो हेः अदन्तादङ्गात् परस्य हेः लुक् भवति लुक् इत्युक्ते लोपः अधिप्रभृतिभ्यः शपः लुक् प्रत्ययस्य लुक्श्लुलुपः प्रत्ययलोपः लुक् शब्देन उच्यते अतः अदन्तादङ्गात् परस्य हेः लुक् भवति सरलं वयं जानीमः एव भव हि सो भव सि सेर्ह्यपिच्च इत्यनेन हि आदेशः तस्य लोपे भव इत्येव रूपम् एवं दिव्य हि दिव्य तुद हि तुद चोरय हि चोरय अदन्तम् अङ्गं यत्र यत्र अस्ति तत्र हेः लुक् भवति तृतीयमस्ति उतश्च प्रत्ययात् असंयोगपूर्वात् सो अतो हेः इति समनन्तरम् इदं सूत्रं प्रत्ययात् उतः प्रत्यय उकारः कुत्र भवति स्वादिभ्यः श्नुः इत्यत्र श्नु प्रत्यये भवति तनादिक्रीभ्य उः इत्यत्र उप्रत्यये भवति सो उतश्च प्रत्ययात् असंयोगपूर्वात् सो असंयोगपूर्वात् प्रत्यय उकारात् परस्य हेः लुक् भवति सुनु हि इति स्थिते हेः लुकि सुनु इत्येव रूपम् एवं तनु हि तनु इदं सूत्रं स्मरन्ति वा कुत्र दृष्टम् इत्युक्ते लोपश्चास्य अन्यतरस्यां वोः इति प्रसंगे अग्रिमं सूत्रमस्ति लोपश्च अस्य अन्यतरस्यां मोः अस्य कस्य प्रत्यय उकारस्य मोः मकार वकारयोः परयोः लोपः इति दृष्टं ततः पूर्वं हेः लुक् अनेन विधीयते तेन सूत्रेण उकारस्य लोपः विधीयते अत्र तु तस्मात् उकारात् परस्य हेः लुक् भवति असंयोगपूर्वः भवेत् अत एव शक्नुहि प्राप्नुहि तत्र उकारात् पूर्वं संयोगः अस्ति ककार नकार संयोगः पकार नकार संयोगः तादृशेषु हेः लुक् न भवति हि इति श्रूयते यदि संयोगः नास्ति तदा लोपः भवति एवं हेः परिवर्तनद्वयं शक्यम् एकं लोपः अङ्गम् अदन्तमस्ति चेत् लोपः अथवा असंयोगपूर्वः प्रत्यय उकारः अस्ति चेत् लोपः भवति झलन्तम् अङ्गम् अथवा हु धातुः अस्ति चेत् धि आदेशः भवति अन्यत्र हि इत्येव श्रूयते अवगतं केपि प्रश्नाः one note go to meeting is slightly different than go to webinar you can all unmute yourselves and ask because this is like a meeting so keep yourself muted to avoid disturbance किन्तु प्रश्नः अस्ति चेत् स्वयं प्रष्टुं शक्नुवन्ति
अस्ति। अस्तु, एतावता किं ज्ञातं? लोटो लङ्वत्, लङ्लकारवत् नित्यं ञितः इति वस्मसोः सकारलोपः, तस्थस्थ एतेषां तां तं त आदेशाः भवन्ति। एरुः इकारस्य उकारादेशः भवति। सेः हि सिप् प्रत्ययस्य हि आदेशः भवति। तस्य परिवर्तनं भवति, धी आदेशः अथवा लोपः भवति। एतावत् ज्ञातम्। अग्रे गच्छामः तमेव क्रमम् अनुसरन्तः। मेर्निः, बहु सरलं, मेः निः। सो सेः मेः एः, आदौ एः केवल इकारस्य, अनन्तरं सेः सि इत्यस्य, इदानीं मेः मि इत्यस्य मिप् प्रत्ययस्य स्थाने नि इति आदेशः भवति। सरलं सूत्रं, लोट् लकारे मिप् प्रत्ययस्य नि आदेशः भवति, अमादेशस्य अपवादः। वैतस्थस्थमिपां तां तं तामः, मी इत्यस्य स्थाने अमादेशः प्राप्तः, किन्तु विशिष्य विहितत्वात् अपवादत्वेन नि आदेशः भवति। भवानी इत्यत्र नि इति अनेनैव भवति। एतत् सर्वमपि परस्मैपदे कार्याणि। इदानीम् आत्मनेपदे किं भवति? आम् एतः, जानीमः टित् लकारः, अतः आत्मनेपदे सर्वत्र टितात्मनेपदानां टेरे इत्यनेन टेः एकारादेशः भवति। तस्य एकारस्य, एतः इत्युक्ते एकारस्य आम् आदेशः भवति। लोट् लकारे एकारस्य आम् इति आदेशः। सो ते प्रथमः प्रत्ययः अस्ति, ते त प्रत्ययः, तस्य एत्वे कृते ते, तस्य एकारस्य आम् आदेशे कृते ताम्, वन्दताम्। सो इते इत्यस्ति चेत् इताम्, वन्द इतां वन्देताम्, वन्दन्ताम्। सो वन्दताम् वन्देताम् वन्दन्ताम्, सर्वत्र एकारस्य स्थाने आम् इति आदेशः, आमेतः इति सूत्रेण। सवाभ्यां वामौ, सवाभ्याम् एतः इति अनुवर्तते। एकारस्य, कीदृशस्य एकारस्य? सवाभ्यां परस्य, सकार वकाराभ्यां परस्य एकारस्य व अम् इति आदेशौ भवतः। सकारात् परः एकारः अस्ति चेत् व इति आदेशः भवति, वकारात् परः एकारः अस्ति चेत् अम् इति आदेशः भवति। कुत्र भवति सकारात् परः एकारः? धासः से, से इति प्रत्यये सकारात् परस्य परः एकारः, तस्य व इति आदेशे स्व, वन्दस्व मोदस्व इत्यादिषु स्व इति भवति। एवमेव वकारात् परः एकारः द्वे इत्यस्य अस्ति। वस्तुतः प्रत्ययः ध्वं, तस्य टितात्मनेपदानां टेरे इति एत्वे कृते द्वे इति भवति, पुनः तत्र ध्वम् इत्येव भवति। एतत् सूत्रं नास्ति चेत् ध्वाम् इति भवेत्। आमेतः इस् अ जनरल थिंग, सर्वत्र आम् इति श्रूयते, किन्तु अत्र तु ध्वम् इत्येव भवेत्। सो इट् इस् अ रिवर्स्। सो आदौ ध्वम् इति प्रत्ययः, तत्र टितात्मनेपदानां टेरे इति एत्वं, पुनः सवाभ्यां वामौ इत्यनेन अम् आदेशः। सो ध्वम्, सो स्व इथां ध्वम्, ताम् इताम् अन्तां स्व इथां ध्वम् इति प्रत्ययाः। मेर्निः आमेतः सवाभ्यां वामौ। अन्ते उत्तमपुरुषस्य, आडुत्तमस्य पिच्च। लोट् लकार उत्तमपुरुषप्रत्ययानां परस्मैपदे अपि आत्मनेपदे अपि उत्तमपुरुषप्रत्ययस्य आट् आगमः भवति।
आट् उत्तमस्य पिच्च उत्तमपुरुषप्रत्ययानाम् आडागमः भवति लोट्लकारे। सो मी मेर् निः इत्यनेन नि आदेशः तस्य आडागमः टित्वात् आद्यन्तौ टकितौ इति आदौ भवति आनि। वस् नित्यं ङितः इत्यनेन लोपे व तस्य आडागमे आव। मस् पुनः नित्यं ङितः इति सलोपे म आडागमे आम। आनि आव आम इति प्रत्ययाः एव। सो आट् आगमः भवति। अपि च अन्तिमं सूत्रमस्ति अत्र एतः ऐ उत्तमपुरुषे यः एकारः अस्ति तस्य ऐकारादेशः भवति। एत ऐ लोट्लकारे उत्तमपुरुषप्रत्यये एकारः अस्ति चेत् तत्र ऐकारः भवति। पूर्वं किमुक्तम्? आम् एतः आमादेशः भवति इति सामान्यतः उक्तम्। सवाभ्यां से ध्वे इत्यत्र तु व अम् इति भवति। सो स्व ध्वम् इति उत्तमपुरुषे यः एकारः तस्य ऐकारादेशः भवति। अतः ए प्रत्ययः अस्ति वस्तुतः इट् वहि महिङ् इट् टितात्मने पदानां टेरे इत्यनेन एकारः तस्य ऐकारः भवति। आडुत्तमस्य पिच्च इत्यनेन आडागमः। सो यु गेट् आ ऐ आटश्च यत्र यत्र आट् भवति अग्रे अच् अस्ति चेत् आटश्च इति वृद्धिः भवति। So the moment you see art anywhere, आटश्च इत्यत्र निर्बन्धः नास्ति। धातोः आडागमः वा प्रत्ययस्य आडागमः वा यत्र कुत्रापि आडागमः भवति चेत् अग्रे अच्वर्णः अस्ति चेत् आनि आव आम इत्यत्र कुत्रापि अज्वर्णः नास्ति। अत्र तु अच् अस्ति चेत् आटश्च इति वृद्धिः ऐ ऐ आवहै वहि प्रत्ययः टितात्मने पदानां टेरे इत्यनेन एत्वे वहे इति भवति। एत ऐ इति ऐत्वे वहै आडुत्तमस्य पिच्च इति आडागमे आवहै एवम् आमहै। एतत् सूत्रद्वयम् उत्तमपुरुषे एव। आडुत्तमस्य पिच्च इति परस्मैपदे अपि भवति आत्मनेपदे अपि भवति। एत ऐ इति तु आत्मनेपदे एव यतोहि परस्मैपदे एकारः नास्ति। सो यद्यपि सूत्रे आत्मनेपदम् इति नोच्यते परस्मैपदे एकारः नास्ति इत्यतः न भवति। आत्मनेपदेषु एकारस्य ऐकारः भवति। ऐ आवहै आमहै इति प्रत्ययाः परस्मैपदे तु आनि आव आम इति प्रत्ययाः। अन्तिमं सूत्रमस्ति लोट्लकारस्य विषये। जानीमः तत्र भवतु भवतात् इति रूपद्वयं भवति। एवमेव भव भवतात् तत्र तात् इति यदस्ति तत्र सूत्रमस्ति तुह्योस्तातङ् आशिष्यन्यतरस्याम्। साक्षादर्थः सरलः। तुह्योः तु इत्यस्य हि इत्यस्य स्थाने तातङ् इति आदेशः भवति। कदा भवति? आशिषि। आशीरर्थे यः लोट्लकारः तत्रैव भवति। अतः भवतात् इत्युक्ते तत्र आशीरर्थः एव। विद्यादिषु अर्थेषु भवतात् इत्यस्य प्रयोगः कर्तुं न शक्यते। भवतु इति तु सर्वत्र भवति। भवतात् इति आशीरर्थे एव। आशीरर्थे तु हि एतयोः प्रत्ययोः स्थाने अन्यतरस्यां विकल्पेन तातङ् इति आदेशः भवति। तातङ् इत्यत्र तात् इत्येव आदेशः। अकारः उच्चारणार्थः, ङकारः इत्संज्ञकः। सो तु तात् हि तात् इति प्रत्ययः।
So it is a direct adesha. The adesha is optional and it applies only in ashirartha. So ashirarthe rupadvayam bhavati, vidyadishu artheshu tu ekameva rupam bhavati. तुह्योस्तातङ् आशिष्यन्यतरस्याम् इति सूत्रम्. तत्र तातङ् इत्यत्र ङित् अस्ति. सः प्रत्ययः ङित्. ङित्वात् गुणनिषेधः भवति. So because it is a ङित् आदेश, तात आदेशे कृते गुणः न भवति. तिप् प्रत्ययः पित्. पित्सु पित्सु प्रत्ययेषु गुणः भवति. यथा बिभेतु इत्यत्र बिभीतु इति स्थिते सार्वधातुक अर्धधातुकयोः इति गुणे बिभेतु. किन्तु तात आदेशः भवति चेत् बिभीतात्. ङित्वात् किङिति च इति गुणनिषेधः. एवं सुनोतु सुनुतात्. सुनोतु सुनुतात्. सुनोतु इत्यत्र गुणः भवति, सुनुतात् इत्यत्र गुणः न भवति. okay? तत्र अस्मिन् सूत्रे एकः विषयः अस्ति. वस्तुतः प्रत्ययं दृष्ट्वा अनन्तरम् अत्र आगच्छामः. एषः अंशः ज्ञातव्यः. सामान्यतः प्रश्नमपि पृच्छन्ति. प्रत्ययान् सर्वं पूर्णं दृष्ट्वा अत्र आगच्छामः. इदानीं परस्मैपदप्रत्ययाः. तिप् तत्र ति अस्ति. एरुः इत्यनेन सो एरुः इत्यनेन उकारः सो तु इति भवति. तस्य तुह्योस्तातङ् आशिष्यन्यतरस्याम् इति विकल्पेन तात् इति आदेशः. सो तु तात्. तस् तस्थस्थमिपां तां तं तामः. So directly replaced by tam. Tu tat tam antu. झोन्तः अन्ति. इकारस्य एरुः इत्यनेन उकारे अन्तु. यदि अनदन्तम् अभ्यस्तम् अङ्गम् अस्ति तर्हि अदभ्यस्ताद् इति अदादेशः. तत्र पुनः एरुः इति इकारस्य उकारे अतु. अभ्यस्तम् अङ्गम् अस्ति चेत् तु तात् ताम् अतु इति प्रत्ययः. ददातु दत्तात् दत्तां ददतु. अन्यदङ्गम् अस्ति चेत् भवतु भवतात् भवतां भवन्तु. अन्तादेशः. सि सेः स्थाने सेर्हि अपि च इति हि आदेशः. तस्य तुह्योस्तातङ् आशिष्यन्यतरस्याम् इति विकल्पेन तात आदेशः. So he, tat, tam, ta. So all these three are exactly the same as lang. Tas, thas, tha, tam, tam, ta. Mi, mehe, mernihi इत्यनेन नि आदेशः. आडुत्तमस्य पिच्च. Where is it? मेर्निहि इति नि आदेशः. आडागमः. आडुत्तमस्य पिच्च इत्यनेन आडागमः. वस् नित्यं ङितः इति सकारलोपः. व तस्य आडुत्तमस्य पिच्च इति आडागमे आव. मस् सकारलोपः. आडागमः आम. सो तु तात ताम अंतु. हि तात तम त आनि आव आम. स्पष्टम्? आत्मनेपदप्रत्ययान् पश्यामः. तत्र सर्वत्रापि टितात्मनेपदानां टेरे इति भवति. एत्वे कृते आम् एतः. So ta becomes te becomes tam. So atam ate atam. Jha becomes ante. Jhontah and titatmanepadanam tere antam. So tam आताम अथवा इताम. अंगम अदंतम अस्ति चेत् इताम, नो चेत् आताम. अन्ताम अताम. थास थासस्य इत्यनेन से आदेशः. सवाभ्यां वामौ इत्यनेन व आदेशः. सो स्व आथाम अथवा इथाम. ध्वम तत्र प्रत्यये टितात्मनेपदानां टेरे इति एत्वं.
ततः अम्मादेशः. सो स्व इथां ध्वम् इ प्रत्ययः आदौ टित आत्मनेपदानां टेरे, अनन्तरम् एत ऐ एकारस्य ऐकारः, आडुत्तमस्य पिच्च इति आडागमः, आ ऐ इति स्थिते आटश्च इति वृद्धिः. तत्तु सन्धिकार्यं विशिष्य वक्तव्यं नास्ति. यत्र यत्र आडागमः भवति तत्र वृद्धिः. सो ऐ आवहै. सो वहि एत्वम् एकारस्य ऐकारः आडागमः. आवहै आमहै. So we will take it again with the anga. Angam adantam asti chet. So tu tat tam antu. Hi tat tam ta ani ava ama. Tam itam antam swa itam dhvam ai avahai amahai. Iti pratyayaha. Atra bahu mukhyah amshah pith pratyayaha. सामान्यतः एतावत् पर्यन्तं किं कृतं? तिप् सिप् मिप् इति तिप् पित् प्रत्ययाः, अन्ये सर्वे अपित् प्रत्ययाः इति अस्माकं मनसि आसीत्. किन्तु इदानीम् उत्तमपुरुषप्रत्ययाः सर्वेपि पित् प्रत्ययाः. तु इति पित् प्रत्ययः. तात् इति तु ङित्, तुह्योस्तातङ् स्वयं ङित् अस्ति. सेहे हि अपित् इति उक्तत्वात् सोऽपि पित् नास्ति. मध्यमपुरुषे पित् प्रत्ययः नास्ति. तु इति पित्. उत्तमपुरुषप्रत्ययाः सर्वेपि पितः. अतः यत्र यत्र गुणः कर्तव्यः तत्र स्मर्तव्यमेव. यद्यपि अदन्तमङ्गम् अस्ति चेत् अत्र गुणस्य प्रसक्तिः नास्ति, तथापि अनदन्तेषु अङ्गेषु उत्तमपुरुषप्रत्यये सर्वत्र गुणः भवति. अपि च अत्र हि इत्यस्ति अङ्गम् अदन्तम् इत्यतः अतो हेहे इत्यनेन हेहे लुक् भवति. So the zero means there is no pratyaya. Pratyayasya luk bhavati. Angam yadasti tadeva bhava patha ityeva rupam bhavati. So tu tat tam antu hi tat tam ta ani ava ama tam itam antam swa itam dhvam ai avahai amahai. Sutram kim kim asti tasthasthamipam tam tam tamaha. Because of loto langvat tarapi smartavyam. Loto langvat iti atireshat tasthasthamipam tam tam ta nityam nitaha iti sakara lopaha. E ruhu iti ti ityasya anti ityasya ikarasya ukaradeshaha. Serhya picca iti sipratyayasya hi adeshaha. Tuhyoho vikalpena tatang bhavati. आडुत्तमस्य पिच्च इति उत्तमपुरुषे आडागमः. आत्मनेपदे टित आत्मनेपदानां टेरे इति सर्वत्र एत्वं क्रियते. कृते आमेतः इति आमादेशः ताम् इताम् अन्ताम् इथाम् इति चतुर्षु स्थलेषु भवति. समाभ्यां वामौ इत्यनेन से इत्यस्य स्व, द्वे इत्यस्य ध्वम्. उत्तमपुरुषे एत ऐ इति ऐकारः आडुत्तमस्य पिच्च इति आडागमः भवति. एकः प्रश्नः अस्ति लुक् लोपः एतयोः कः भेदः इति. तत्र प्रत्ययस्य लोपः इत्यस्ति लुक् श्लू लुप् इत्यस्ति. कः भेदः? न लुमताङ्गस्य इति निषेधः अस्ति. यत्र लुमता लुमान् इत्युक्ते लुक् श्लू लुप्. So common term for these three is called lumat. Lu asya asti iti lumat. So lumata lupte tatprayuktam angakaryam na bhavati. So if you are deleting anything by luk, you cannot do further angakarya depending on that pratyaya. If you delete by a normal lopa, even after the pratyaya is deleted, pratyaya lope pratyaya lakshanam iti ashritya tat prayuktam angakaryam bhavati. We still behave as if the pratyaya is there and you can transform the anga assuming that the pratyaya is there. But if it is a luk, shlu or lup, there we cannot do further angakaryas depending on the deleted pratyaya. Sayeva bhedaha lopasya luk, shlu or lup ityasya.
Sutra number for look. Look iti prithak na, as in every case. For example, ato he ityanena he look vidhiyate. Tatra 64105 sutra sankhya. Adiprabhatibhyah shapaha ityanena shapaha look vidhiyate. So vidhi sutram bhinnam bhinnam bhavati. Kintu pratyayasya luk shlu lupaha iti samgya sutram. Tattu prathamadhyaye prathamapade asti. वृद्धिराद्यन्तपदव्ययीभावः प्रत्ययस्य लुक्. So 61, 1161 is प्रत्ययस्य लुक् श्लुलुपः. भगिनी एकः प्रश्नः तातम् इत्यत्र तात् एव आदेशः भवति किल अङ् इत्यत्र किं भवति अ इति उच्चारणार्थं वा उच्चारणार्थम् इत्संज्ञा नास्ति तत्र इत्संज्ञा इत्युक्ते तत्र प्रयोजनं भवेत् इति सर्वत्र व्याकरणशास्त्रे नियमः कोऽपि वर्णः इत्संज्ञकः अस्ति चेत् तदाधारेण किमपि कार्यं भवति यत्र तु तथा कार्यं नास्ति किन्तु तत्र तकारङकारयोः संयुक्तयोः उच्चारणं न शक्यते ङकारस्य प्रयोजनमस्ति ङित्वस्य प्रयोजनमस्ति अतः ङित् इत्संज्ञ ङकारः इत्संज्ञकः किन्तु अकारस्य इत्संज्ञा नास्ति तदाधारेण किमपि कार्यं न भवति अतः केवलम् उच्चारणार्थः अकारः इत्युच्यते अन्यः प्रश्नः आडुत्तमस्य पिच्च इत्यत्र पिच्च इत्यत्र कः अर्थः पित् च पित् भवति अत एव अत्र पित् प्रत्ययः अस्ति चेत् तत्र गुणः भवति भवितुम् अर्हति इत्यर्थः आडागमः यदा क्रियते तदा प्रत्ययः पित् भवति यथा सेर्ह्य पिच्च इत्यत्र पित् सिप् प्रत्ययः मूलतः पित् किन्तु तस्य अपित्वम् अतिदिष्टम् एवमत्र प्रत्ययः पित् नास्ति वस् मस् इत्यादयः पित् प्रत्ययाः न किन्तु आडागमे कृते ते सर्वेपि पित् प्रत्ययाः भवन्ति पित्वात् गुणः कर्तुं शक्यते इत्यर्थः अन्ये केऽपि प्रश्नाः Yes. In the homework I am getting confused with aprinan. Can you please explain once? I am getting stuck up in the middle. एतत् समाप्य कुर्मः अन्ते Okay. सो अग्रे अनदन्तम् अङ्गम् अस्ति चेत् किं भवति सो समानं मोस्ट्ली सेम् सो तू ता ताम् अन्तु हि धी अत्र किं भवति अङ्गम् अनदन्तम् अस्ति चेत् यदि हु धातुः अथवा झलन्तः धातुः तर्हि धी आदेशः भवति so there is the possibility of having धी यदि प्रत्यय उकारः अस्ति तर्हि लुक् भवति उतश्च प्रत्ययाद् असंयोगपूर्वात् किमपि नास्ति चेत् हि इत्येव भवति तत्र तं धातुं दृष्ट्वा तत्र किं भवति इति निश्चेतव्यं भवति अतः हि अथवा लुक् अथवा धी इति त्रयस्यापि सम्भवः अस्ति अत्रापि पित् प्रत्ययाः सन्ति आताम् आथाम् इत्यत्र आतोङितः इति इ आदेशः न भवति अताम् इत्यत्र आत्मनेपदेष्वनतः इति अदादेशः विशेषः so these three are the places where it differs from the previous one so tatra itam itham antam iti asit idanim tu atam atham atam ityasti hi इत्यस्य विषये अपि भेदः भवति तत्र निश्चयेन लुगेव भवति अतो हेः इति अत्र सम्भवत्रयम् अस्ति अङ्गम् अभ्यस्तम् अस्ति चेत् तत्र पुनः आत्मनेपदे समानम् आताम् आथाम् अताम् परस्मैपदे अदभ्यस्तादित्यनेन अदादेशे तु तात् ताम् अतु इति भवति अत्र हि अथवा धी लोपस्य संभवः नास्ति यतः तृतीयगणे अदन्तम् अङ्गं नास्ति उकारः प्रत्यय उकारः अपि नास्ति अतः हु धातोः केवलं धी आदेशः भवति अन्यत्र सर्वत्र हि इत्येव श्रूयते सो हि अथवा धी तात्तं त आनि आव आम
सो प्रत्ययाः तत्र क्लेशः इति नास्ति किन्तु सूत्राणि स्मर्तव्यानि. सो as I said, यदि लाधिकारः कण्ठस्थीक्रियते तर्हि तत्र महत् सारल्यं भवति. अस्तु. In A there is no आडागम इति प्रश्नः अस्ति. अस्त्येव करणीयमेव. तत्र बहुधा तत्र दोषः क्रियते. सो ई टित आत्मने पदानां टेरे इत्यनेन एत्वम्, एत ऐ इत्यनेन ऐत्वम्, किन्तु तत्र स्थगयितुं न शक्यते. We cannot stop there because आडागम will happen. आडुत्तमस्य पिच्च इत्यनेन आडागमः भवति. पुनः आटश्च इत्यनेन वृद्धौ ऐ. यद्यपि तत्रैव ऐ इति सिद्ध्यति तथापि आडागमः कर्तव्यः, वृद्धिरपि कर्तव्या. अस्तु. अन्ये केऽपि प्रश्नाः? अस्ति भगिनि. हा, अदन्त अनदन्त धातु प्रश्नः अस्ति. तत् गणविषये नास्ति इति चिन्तयामि. इदानीं भादिगणे अपि अनदन्त धातुः भवितुं शक्यते वा? धातुः न, अङ्गमेव. अस्माभिः प्रथमस्तरादपि सार्वधातुकेषु अङ्गं. भादिगणे सर्वाणि अङ्गानि अदन्तानि. सर्वत्र शप् अस्ति. शप् अस्ति चेत् अतः अदन्तमेव अङ्गम्. एक्सेप्ट् देर् आर् वेरि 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 फ्यू एक्सेप्शन्स्. यथा मया उक्तं श्रु धातुः भादिगणे अस्ति किन्तु तत्र विकरणः श्नु विकरणः विधीयते. अतः विकरणभेदः यत्र अस्ति तत्रैव भेदः. नो चेत् भादिगणे सर्वाणि अङ्गानि अदन्तानि. दिवादिगणे सर्वाणि अङ्गानि अदन्तानि. दीव्य श्यन् प्रत्यये कृते इति अदन्तमेव. तुदादिगणे श सर्वाणि अङ्गानि अदन्तानि. दशमगणे अपि सर्वाणि अदन्तानि एव. So except the very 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 rare exceptions, it is fixed. It also depends on dhatu's last letter. No, right? This anga does not depend on it. That is why the sarvadhatuka, see, the biggest thing in sarvadhatuka lakara is you are making all dhatus uniform by adding that vikarana pratyaya in between. What does the vikarana do? It makes all angas uniform. Santi vadigane sarvavidhaah dhatavah santi kintu angam kim bhavati adantameva bhavati. That is why all forms of vadigana are similar. कुत्र भेदः भवति इत्युक्ते द्वितीयगणे यदा विकरणप्रत्ययस्य लोपः भवति तदा धातौ किमस्ति इति द्रष्टव्यं भवति. पुनः रुधादिगणे यत्र श्नं प्रत्ययः मध्ये भवति तत्र किमस्ति इति द्रष्टव्यं. किन्तु अन्यत्र सर्वत्रापि धातोः अन्ते विद्यमानस्य वर्णस्य साक्षात् तिङ् प्रत्ययेन सह योजनं न भवति सार्वधातुकलकारेषु. Okay, thank you. So यावत् पर्यन्तं वयं सार्वधातुकलकारेषु स्मः तत्र गणः एव ज्ञातव्यः. गणः ज्ञायते चेत् कार्यं ज्ञायते. यदा अर्धधातुकं प्रविशामः तत्र गणभेदः नास्ति. तत्र केवलं धातुः एव द्रष्टव्यः, गणः न द्रष्टव्यः. So for any of the ardhadhatuka lakaras, it does not matter which gana. Only the dhatu participates. But in sarvadhatuka lakaras, and of course sarvadhatuka pratyayas like Kshatrishyanach, the dhatu does not participate independently. It always comes along with the vikarana, which makes those as uniform for the anga. Okay. Astu adyatanagraha karyam. So we will move one step ahead. I have taught the pratyayas. I want you to try to do the next step, which is the anga karya. Nutanam kimapi nasti. We have already repeated it twice. Latlakare drishtam evam langlakare drishtam. Atra ekameva sutram nutanam asti. Anyat kimapi nasti. There is only one dhatu, one form for which we haven't studied the sutra. Everything else is the same. Same as in for sandhis and all, you will have to use some of your other knowledge. But then there is nothing new. Okay, so first thing, practice these pratyayas. Then
there is just this one. Take an adanta anga, take these pratyayas. Say bhava ityasti. So you have to be sure you are taking the correct set. So bhava tu, bhavatu, bhavatat, bhavatam, bhava antu, ato gune bhavantu. Bhava, he, the he is deleted by ato he he. So bhava, bhavatat, bhavatam, bhavata. Bhava ani, akasavarne dirghaha. So bhavani, bhavava, bhavama. Kimapi nasti. So it is the whole difficulty is only in the pratyayas. The next step is what you already know. So what I want to do is next class, each of you can take one of these. There are 7. So Adantamangam, you can just take one. All others are the same. Divadi, Tudadi, Churadi Gane, Sarvam Samanameva, Ataha Ekena Alam. Anya Ganaha. So I request each of you to take one Gana and explain what are the forms. As I said, there is nothing new. Kutrapi sandeha asti chet mam prichantu sandesha dwara, WhatsApp, either in the group or personally, it is fine. But request you to please volunteer for one of these. Okay, you can take, there are 7. So you can write your names in WhatsApp, whoever wants to take. So please take one of these, work out the forms. The forms are also actually available. ashtadhyayi.com gachanti chet tatra rupani santi. Pratyayah asti, rupam asti, tatra katham anetavyam ityeva. Tatrapi nutanam kimapi nasti. So please volunteer. You write your names in the group and say if you want, which one you want to take. If there are more than 7 volunteers, we can even split these. You can each take one dhatu. Okay. So I'm sure anybody wants to do, all of you can do one each, and please put that effort. See, Shastradhyayanam katham swayam kiyad adhyetum shakyate. So margadarshanameva kartum shakyate. So each and one, it is not possible and it is not practical to teach. It doesn't, I mean, I can do. Pratyekam maya vaktum shakyate kintu bhavatam prayojanam bhavadbhihi adhiyate chedeva bhavati. Okay. So idanim gatavargasya kaha samayah. So navavadanam jatam, but I still think we can do the homework of the class before that, right? We had 6 left. So can somebody volunteer quickly, please? Asunma. Mamata. Yes, Mamata Bhagini. Vadatu. Asunma, Shwi Abhishave Dhatu, Swadigane, Chakarmakaha Anit, Ubhayapadi. तत्र धातु निमित्तकार्याणि हलन्त्यम् इति इकारस्य लोपः, हलन्त्यं तस्य लोपः, शु इति स्थिते धात्वादेः शः सः सु। इदानीम् अनद्यतने लङ् इति सु लङ्, लङ् लकारः, लुङ् लृङ् लङ् ष्वडुदात्तः इति अडागमः। अडागमः लुङ् लङ् लृङ्क्षु अडुदात्तः अडुदात्तः आसुल्। एतत् उत्तमपुरुष बहुवचनरूपं। लङ् लकारस्य उपदेश अजनुनासिका इति तस्य लोपः इति नकारस्य लोपः ल इति स्थिते लस्य तिप्तस्जि सिक्तस्थ मस् तां ध्वं तां मिस् इत् वहि महि इति उत्तमपुरुष बहुवचने मस् इति प्रत्ययः। आ सु मस् नित्। इदानीं स्वादिगणस्य विकरणप्रत्ययः स्वादिभ्यः श्नुः इति विकरणप्रत्ययः। आ सु श्नुः श्नु मस्। शकारस्य लशक्वतद्धिते इति शकारस्य लोपः। नु इति स्थिते नित्यं ङितः इति सूत्रेण मस् इत्यत्र सकारस्य लोपः।
असुनुम इति असुनुम इति रूपम् असुन्म इत्यत्र लोपश्चास्यान्यतरस्याम् इति विकल्पेन मकारस्य उकारस्य लोपः असुन्म इति सम्यक् सो लोपश्चास्यान्यतरस्यां वोः इति लोपे असुन्म लोपः न क्रियते चेत् असुनुम सम्यक् धन्यवादाः अग्रिमम् अतन्वत भुवनेश्वरी भगिनी प्रयत्नं करोमि भगिनी आमाम् तनु विस्तारे तनादिः उभयपदी सकर्मकः सेट् अनन्तरं तन् लङ् अनध्यतने लङ् इति लङ् लकारप्रत्ययः तन् इल् उपदेशे जननासिके इत् हलन्त्यं तस्य लोपः इति लटि इत् संज्ञा तन् इल् लुङ् लङ् लृङ् श्व रुदातः इत्यनेन अडागमः तन् झ लस्य सार्वधातुक इति सार्वधातुकार्धधातुकयोः टिप् तस्थि तिप् थिप् दस् झि लस्य तिप् दस् झि then तन् अत आत्मनेपदेष्वनतः इति ततः पूर्वं विकरणः विकरणप्रत्ययः then अतन् विकरणप्रत्ययः तनादिक्रियेभ्यः इत्यनेन उ विकरणप्रत्ययः प्रत्ययः तन् उ झ अनन्तरं आत्मनेपदेष्वनतः इति अतादेशः न उ अत अनन्तरम् अतन् इको यणचि इत्यनेन यणादेशः अतन् इव् अत सम्यक् इति सिद्ध्यति तावदेव धन्यवादः सम्यक् धन्यवादः नेक्स्ट् व्यक्रीणीध्वं पर्वतवर्धिनी भगिनी न श्रूयते भगिनी you are unmuted but I can't hear you. Maybe you should check your mic. अन्ये केपि व्यक्रीणीध्वं प्रिया भगिनी वदतु व्यक्रीणीध्वं डुक्रीं द्रव्यविनिमये त्रयादि उभयपदी वि उपसर्गयुक्त क्री आदिर्न्युटुडवः हलन्त्यं तस्य लोपः इत्यनेन क्री भवति क्री लङ् अनद्यतने लङ् हलन्त्यं तस्य लोपः क्री इल् क्री ल देन् क्री द्वं लस्य तिप्तस् जि मिप्वस् द्वं भवति देन् लुङ् लङ् लृङ् श्वडुदातः इति सूत्रेण अडागमः भवति अक्रीद्वम् and then क्रयादिभ्यः श्ना अक्री श्नाध्वं लशक्वतद्धिते तस्य लोपः अक्रीनाध्वं then अट्कुप् वाङ्नुं व्यवायेपि अक्रीणाध्वं then ई हल् यगोः अक्रीणीध्वं and then द्वं अक्रीणी द्वं then with vi उपसर्गयुक्त इको यणचि इत्यनेन व्यक्रीणीध्वं सम्यक् सो वि तत्र उपसर्गः अस्ति चेदपि
किमर्थं मया सोपसर्गं दत्तं तत्र अडागमः धातोः आदौ एव भवति अतः उपसर्गः अस्ति चेदपि धातोः आदौ अकारः को एणचि इत्यनेन एणादेशः व्यक्रीणीध्वं सम्यक् अग्रे अप्रीणन् anybody else Bharati no okay we'll quickly go through because it's already time so pri dhatuh tarpane kantau cha kriyadigane so lang lakarah anadyatane lang lung lang ring shvadudattah a pri l तत्र झि प्रत्ययः तिप्तस् झि इति क्रियादिभ्यः श्ना अप्रीना झि झोन्तः इत्यनेन अन्तादेशः सो अप्रीना अन्ति तत्र अन्ति इत्यत्र इकारस्य इतश्च इत्यनेन लोपः अप्रीना अन्त् श्नाभ्यस्तयोरातः आकारस्य अजादिप्रत्यये परे लोपः सो द akara of na is deleted so aprin ant संयोगान्तस्य लोपः इति तकारस्य लोपः अप्रीन् अन् अट्कुप्वाङ्नुं व्यवायेपि इति णत्वे अप्रीणन् सो श्ना इत्यस्य आकारस्य लोपः श्नाभ्यस्तयोरातः इति सो आदः अधभक्षणे धातुः लङ्लकारः आडजादीनाम् इति आडागमः धातुः अजादिः अस्ति सो आ अद् आडागमे कृते झटिति आटश्च इति वृद्धिः सो आद् ल सिप् प्रत्ययः शप् कर्तरि शप् इत्यनेन शप् तस्य अधिप्रभृतिभ्यः शपः इत्यनेन लुक् भवति सो आद् सि तत्र हलन्तम् अस्ति इत्यतः हल्ज्ञाभ्यो दीर्घात् इति आदौ इकारस्य इतश्च इति लोपः तत्र हल्ज्ञाभ्यो दीर्घात् इत्यनेन लोपे प्राप्ते अधः सर्वेषाम् इति सूत्रेण अडागमः विधीयते so there is adagama for the pratyaya so ad a s rutvam visargah adah so adat adah ubhayatrapi adah sarvesham ityanena adagamah bhavati so antimam ahan so hana dhatuh hana himsagatyoh langlakaraha adagamah tip अथवा सिप् उभयथापि अहन् इत्येव रूपं प्रत्यय इकारस्य इतश्च इति लोपः प्रत्ययस्यैव हल्ज्ञाभ्यो दीर्घात् सुतिस्य प्रक्तं हल् इत्यनेन लोपः so we get अहन् whether it is tip or sip अहन् इत्येव रूपं भवति okay so there was one thing which I wanted to discuss in तातङ् किन्तु अद्य समयः अतीतः अतः or let's quickly finish it because I might forget it next time. So I am आर्थिक विचारः ज्ञातव्यः तत्र तातङ् इत्यस्ति तत्र प्रश्नः सः ङित् अस्ति अलोन्त्यस्य ङिच्च आदेः परस्य अनेकाल्शित् सर्वस्य इति सूत्राणि सन्ति यदि कस्यचित् विलम्बः अस्ति please feel free to leave I just complete this so you can catch up with the recording if you want तत्र तु इत्यस्य तात इति आदेशः भवति सः ङित् अस्ति तर्हि ङिच्च इत्यनेन अन्तादेशः भवेद्वा अनेकाल्शित् सर्वस्य इति सर्वादेशः भवेद्वा इति प्रश्नः तत्र इदं कौमुदी वाक्यानि अत्र सन्ति आशिषि तुह्योः तातङ् वा स्यात् अनेकाल्त्वात् सर्वादेशः तात इत्यत्र त आत् अनेकाल् आदेशः अतः सर्वादेशः भवति इति उच्यते किमर्थं सर्वादेशः ङिच्च इत्यनेन ङित्वात् अन्त्यादेशः भवेत् किल यतोहि ङिच्च इति सूत्रम् अनेकाल्शित् सर्वस्य इति सूत्रस्य अपवादः अलोन्त्यस्य इति उत्सर्गः अनेकाल्शित् सर्वस्य इति अलोन्त्यस्य इत्यस्य अपवादः ङिच्च इति अनेकाल्तस्य अपवादः सो अनेकाल् आदेशः चेदपि ङित् अस्ति चेत् अन्त्यादेशः भवति इत्युच्यते यद्यपि ङिच्च इत्ययम् अपवादः तथापि अनन्यार्थ ङित्वेषु अनङादिषु चरितार्थः तत्र किमुच्यते
सत्यं ङिच्च इति अनेकाल्शित् सर्वस्य इत्यस्य अपवादः किन्तु यत्र ङकारस्य इत्संज्ञक ङकारस्य अन्यत् किमपि प्रयोजनं नास्ति यथा सख्युरनङ् इत्यनेन सखिशब्दस्य अनङादेशः विधीयते तत्र अनङ् इति ङकारस्य किमपि प्रयोजनं नास्ति तत्र ङित्वसामर्थ्यात् ङिच्च इत्यनेन अन्तादेशः भवति सो सखी इत्यत्र अन्त्यस्य इकारस्य अन् इति भवति सखन् इति भवति तत्र अनन्यार्थङित्वेषु यत्र ङित् अनन्यार्थः अन्यार्थः न भवति ङित्वस्य अन्यत् किमपि प्रयोजनं नास्ति तत्र चरितार्थः तत्र ङिच्च इत्यनेन अन्त्यादेशः भवति इति गुणवृद्धि प्रतिषेध संप्रसारणाद्यर्थतया संभवत् प्रयोजन ङकारे तातङि अत्र तातङ् इत्यत्र तु ङित्वस्य किं प्रयोजनम् इति चेत् गुणवृद्धि प्रतिषेधः किङिति च इत्यनेन गुणनिषेधः वृद्धिनिषेधः अपि च संप्रसारणं तत्र अन्यानि सन्ति अस्माभिः अधीयमानेषु धातुषु न किन्तु वचिस्वपि यजादीनां किति अथवा ग्रहिज्य इत्यनेन ङिति प्रत्यये संप्रसारणं भवति तत्र संप्रसारणादिकं प्रयोजनं भवति सो द पर्पस् ऑफ ङकार इन तातङ् इज टू प्रिवेंट गुण टू प्रिवेंट वृद्धि टू अलाउ संप्रसारण इत्यादि एवं यत्र बहूनि प्रयोजनानि सन्ति गुणवृद्धि प्रतिषेध संप्रसारणाद्यर्थतया संभवत् प्रयोजन ङकारे अत्र ङकारस्य अन्यानि प्रयोजनानि सन्ति अनङ् इत्यत्र किमपि प्रयोजनं नास्ति केवलम् अन्त्यादेश सम्पादनम् एव प्रयोजनम् अत्र तु तातङः ङित्वस्य अन्यानि प्रयोजनानि सन्ति इत्यतः अत्र झटिति ङिच्च इति सूत्रस्य प्रवृत्तिः न भवति संभवत् प्रयोजन ङकारे तातङि मन्थरं प्रवृत्तः मन्थरं मन्दं प्रवृत्तः तत् किमित्युक्ते when it sees the ङिच्च it is like the paribhashas they are always scouting around for where they can apply we call it a linga so wherever there the word guna is there immediately a paribhasha like iko guna vruddhi will jump into the fray it says okay there is guna I will come here or wherever there is something like say shashti immediately shashti sthane yoga will come into action so paribhashas are called into action by specific calling words okay we call them as the linga so this ङिच्च is walking around looking for ways wherever it can operate so wherever it sees a ङakara like anang where there is no other prayojana it will immediately step in and say okay I will give you a prayojana you can be the antyadesha but when it comes to tatang there are so many sutras which are fighting for that ङakara so kiñiticha says okay I will use this ङakara to prevent guna vruddhi a samprasarana sutra will say I will use this ङakara to bring in vruddhi so in that fight ङिच्च takes a back it steps back because it has other places so yatra ananyartha anyat prayojanam nasti tatra ङिच्च ityanena antyadeshah bhavati atra tu it is not the only prayojana for the ङित्वा therefore mantharam pravrittah parena badhyate अत्र ङिच्च अनेकाल्शित् सर्वस्य इत्येतयोः बाध्यबाधक भावः नास्ति अपवादः इत्युक्ते किं निरवकाशत्वम् अपवादस्य बीजम् अनङादेशः सर्वत्र सः अनेकाल् कुत्रापि ङित्वस्य प्रयोजनं नास्ति तदा निरवकाशत्वात् ङिच्च इति अपवादभूतम् अन्त्यादेशं साधयति अत्र तु ङित्वस्य अन्यत् प्रयोजनम् अस्ति इत्यतः now it is a plain vipratished should I do ङिच्च or should I do अनेकाल्शित् सर्वस्य तत्र परेण बाध्यते अनेकाल्शित् सर्वस्य is the parasutra so the Panini has given that order very carefully alontyasya ङिच्च आदेः परस्य अनेकाल्शित् सर्वस्य
अनेकाल्शित् सर्वस्य इति परसूत्रम् अतः अत्र अनेकाल्त्वात् सर्वादेशः एव भवति इह उत्सर्ग अपवादयोरपि समबलत्वात् यद्यपि सामान्यतः ङिच्च इति अपवादः अनेकाल्शित् सर्वस्य इति उत्सर्गः अत्र समबलत्वम् अस्ति यतोहि अनङादिषु ङिच्च इत्यस्य प्रवृत्तेः अवकाशः अस्ति सामान्यतः सर्वादेशः सेर्ह्यपिच्च इत्यादिषु अनेकाल्त्वस्य अवकाशः अस्ति तुल्यबलयोः विरोधः विप्रतिषेधः विप्रतिषेधे परं कार्यम् इति अत्र अनेकाल्त्वात् सर्वादेशः एव भवति न तु ङित्वाद् अन्तादेशः इति सिद्धान्तः. Okay, so I hope it is clear. If not, please listen again. Prayah jnayate. It may take a couple of times to for it to sink in. Okay, any questions regarding this? अस्तु तर्हि येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते. धन्यवादाः.